मयूरध्वजः। द्वापरयुगस्य अन्ते मणिपुरराज्यं मयूरध्वजः नाम राजा पालयति स्म। सः धर्मपरः आसीत्। प्रजानां कष्टम् आत्मनः कष्टं भावयन् सः तासां कापि न्यूनता यथा न भवेत् तथा रक्षति स्म। कदाचित् मयूरध्वजः यागं कर्तुं निश्चितवान्। तदर्थं यागाश्वं विजययात्रार्थं प्रेषितवान्। यागाश्वस्य पृष्ठतः तस्य पुत्रः सुचित्रः रक्षणार्थं गतवान्, यश्च ताम्रध्वजः इत्यपि ख्यातः आसीत्। तत्समये एव धर्मराजः अपि यागम् आरब्धवान् आसीत्। सः अपि यागाश्वं विजययात्रार्थं प्रेषितवान्। यागाश्वस्य पृष्ठतः कृष्णः अर्जुनः च रक्षणार्थं गतवन्तौ। उभौ यागाश्वौ अपि यदा परस्पराभिमुखम् आगतौ तदा सुचित्रः कृष्णार्जुनौ स्मृतिविहीनौ कृत्वा ततः अग्रे गतवान्। किञ्चित् समयानन्तरं कृष्णार्जुनौ सचेतनौ जातौ। अनन्तरं विषयं ज्ञात्वा आवाम् एव स्मृतविहीनौ कृतवतः तस्य राजकुमारस्य पिता कीदृशः स्यात् इति तयोः कुतूहलम् उत्पन्नम्। अनन्तरम् उभौ अपि ब्राह्मणवेषं धृत्वा मणिपुरम् आगतवन्तौ। मयूरध्वजः तयोः सत्कारं कृत्वा आगमनस्य कारणं पृष्टवान्। आगमनसमये मार्गे स्थिते अरण्ये कश्चित् सिंहः मम पुत्रं गृहीतवान्। तदा अहं भवतः बुभुक्षानिवारणार्थं मां खादतु, मम पुत्रं त्यजतु इति प्रार्थितवान्। तदा सः सिंहः, अहं भवन्तं न खादामि, मयूरध्वजस्य शरीरस्य अर्धभागम् आनयति चेत् भवतः पुत्रं त्यजामि इति उक्तवान्। इति ब्राह्मणवेषधारी कृष्णः उक्तवान्। तदा मयूरध्वजस्य पत्नी पत्युः शरीरस्य अर्धभागः इति खलु उच्यते, अतः सिंहस्य आहारार्थं मां नयतु, राजानं त्यजतु इति प्रार्थितवती। तदा कृष्णः, पत्नी पत्युः वामभागः भवति, किन्तु सिंहः राज्ञः शरीरस्य दक्षिणभागम् इच्छन् अस्ति इति उक्तवान्। तथैव भवतु, मम शरीरं कर्तयित्वा दक्षिणभागम् एव स्वीकरोतु इति उक्तवान् मयूरध्वजः। कृष्णः तथा कर्तुं यदा उद्युक्तः तदा राज्ञः वामनेत्रतः अश्रु आगतम्। तद्दृष्ट्वा कृष्णः, रुदता दीयमानं दानं मया न स्वीक्रियते, मनःपूर्वकं दानम् एव श्रेष्ठं भवति इति उक्तवान्। महात्मन्, मम शरीरस्य दक्षिणभागः दानस्य योग्यः जातः, किन्तु तद्भाग्यं वामभागेन न लब्धं खलु, अतः खेदेन मम वामनेत्रं रुदत् अस्ति इति उक्तवान् राजा। अनुक्षणम् एव कृष्णः निजरूपेण प्रत्यक्षीभूय मयूरध्वजम् अतिप्रीत्या आलिङ्गितवान्। राज्ञः धर्मनिष्ठां दानगुणं च दृष्ट्वा कृष्णः अतीव सन्तुष्टः। अनन्तरं कृष्णः राज्ञः यागसमाप्तिपर्यन्तं तत्रैव स्थित्वा धर्मराजस्य यागस्थलं मयूरध्वजम् अपि